चतुष्षष्टितमं दशकं 64 गोविन्दपट्टाभिषेकम्। आलोक्य शैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन्। गर्गोदितो निर्गतितो निजाय वर्गायता तेन तव प्रभावः पूर्वाधिकस्त्वयि अनुराग येषाम् ऐधिष्ठतावद् बहुमानभारः। ततो वमानोदित तत्त्वबोधः सुरादिराजः सह दिव्यगव्या उपेद्य तुष्टावसनष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते। स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमभ्यषिञ्चत्। ऐरावतोपाहृत दिव्यगङ्गा पातोभिरिन्द्रोऽपि च जातहर्षः। जगत्त्रयीशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः। नाकेऽपि वैकुण्ठपतेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात्। कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुमगाः पुरीं त्वं तां वारुणीं कारणमर्त्यरूपः। ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम् उपागतस्तक्षणमात्मगेहं पिता वदत्तच्चरितं निजेभ्यः। हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यैस्त्वमदीदृशस्तान्। स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्नाः खलु गोपसङ्घाः त्वयैव भूमन् पुनरुद्धृतास्ते। करबदरवदेवं देवकुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजां। तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामयेभ्यः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। श्री गुरुवायूरप्पा शरणं श्री हरये नमः।